भवती जानाति भारती भारत माता कन्दन्ति इदानीं पाकिस्तानी उग्रवादिनः पहलगामे सप्तविंशतिपर्यटकानां हत्यां कृतवान्। इदानीं देशं सङ्कटे अस्ति। अहं सैनिकः भूत्वा गृहे तिष्ठामि। असम्भव। अहं स्व एव काश्मीरं गत्वा कार्यसंलग्नः भविष्यामि। विवाहः अनन्तरं भविष्यति। भवान् किं कथयति? भवान् विवाहार्थं गृहम् आनयति। विवाहं सम्पूर्णकृत्वा गच्छतु। नो चेत् सर्वम् अनर्थो भवति। विवाहस्य निमन्त्रणपत्रं वितरणम् अभवत्। अतिथयः मित्राणि निमन्त्रणमपि अभवत्। विवाहमण्डपस्य निर्माणं सम्पूर्णम्। इदानीं विवाहं त्यक्त्वा गच्छतु चेत् सर्वम् अनर्थं भवति। मां कुलक्षणी इति जनाः हसिष्यन्ति। राष्ट्रस्य सङ्कटं भवति इति सत्यं, परन्तु सेवां भवतः देशरक्षा भविष्यति। एतादृशसिद्धान्तं त्यजतु। भारती भवती चिन्तां मा करोतु। अहं सैनिकः। देशरक्षा मम प्रथमं दायित्वमस्ति। विवाहम् अस्माकम् आत्मिकविषयः। देशस्य सुरक्षा सर्वेषां कृते। विवाहस्य आयोजनं व्ययं भिन्नस्तः भवति। भवतु पुनरपि आयोजनं करिष्यामि। भवती मा कन्दन्तु। विवाहम् अनन्तरं करिष्यामि। देशरक्षा मम प्रथमं दायित्वम् अस्ति। मम विवाहसङ्गतम् आत्मीयजनाः सर्वे जानन्ति। तेषां कथं वदामि? किम् उत्तरं दास्यामि? कृपया भवतः सिद्धान्तं त्यजतु। अस्माकं परिवारं सर्वनाशं मा कुरु। भारती असम्भवम्। इदानीं पाकिस्तानेन सह युद्धमपि प्रारब्धः अभवत्। अहं गमिष्यामि अद्य। भवत्याः मातापिता अहं सूचयिष्यामि अधुना एव। भवती मा चिन्तयतु। भवत्याः सह एव मम विवाहः भवति। एतत् निश्चयतं। भवती इदानीं सायं मोदकानि खादित्वा एव गच्छतु। हे भगवान्, अहं क्रीं सिनामि।